अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। मीमांसा परिभाषायां 12वर्षीय पाठ्यक्रमे क्रमप्राप्तः द्वितीयः पाठः पूर्वमीमांसा ग्रन्थानां ग्रन्थकर्तॄणां च परिचयः तस्य अनुवर्तनो भागः। मण्डनमिश्रपर्यन्तम् आलोकनं कृतमासीत्। इदानीं लौगाक्षिभास्करः ग्रन्थकर्तॄणां मध्ये अयं लौगाक्षिभास्करः प्रसिद्धः अर्थसंग्रहस्य कर्ता। व्याकरणे प्रविविक्षूणां कृते कौमुद्याः यत् स्थानं वर्तते तदेव मीमांसायाम् अर्थसंग्रहस्य वर्तते। ग्रन्थकर्ता अस्ति लौगाक्षिभास्करः। नाम अयं प्रकरणग्रन्थः अर्थसंग्रहः। मीमांसा दर्शनस्य प्रकरणग्रन्थः। ये प्रवेष्टुमिच्छन्ति तत् शास्त्रम् अधिकर्तुमिच्छन्ति तेषां कृते अयं सर्वप्रथमः प्रकरणग्रन्थः, प्रवेशग्रन्थः इत्यर्थः। एतद्ग्रन्थस्य आधारेण एव तच्छास्त्रे प्रवेशं कुर्वन्ति। तत्कृते एकं दृष्टान्तं दत्तं। यथा व्याकरणस्य कृते कौमुदी भवति तथा यथा न्यायस्य कृते तर्कसङ्ग्रहः भवति तथा एवम्। अतः अयं यथा वैशेषिकदर्शनस्य कृते वैशेषिकदर्शनस्य कृते एकः प्रकरणग्रन्थः अस्ति खलु। तर्कसङ्ग्रहः नहीं, तर्कभाषा यथा तर्कभाषा तथा। ग्रन्थकर्ता अस्ति श्रीलौगाक्षिभास्करः अस्य ग्रन्थस्य। डॉक्टर कीत् इति कश्चन पाश्चात्यः विमर्शकः कीत् कृते इंडियन् लॉजिक् ग्रन्थे लौगाक्षिभास्करः मुद्गलपुत्रः रुद्रप्रपौत्रः इति श्रूयते। अयं लौगाक्षिभास्करः मुद्गलस्य पुत्रः इति दर्शयति सः। रुद्रप्रपौत्रः इति चेत् रुद्रः तस्य प्रपितामहः इति ज्ञायते, पितामहः इति ज्ञायते। पिता मुद्गलः, पितामहः रुद्रः। ग्रन्थस्य पितामहः, पिता पितामहः, पौत्रः भवति तर्हि। अयं पौत्रः, तस्य पिता कः? मुद्गलः। पितामहः कः? रुद्रः। एवं ग्रन्थकर्ता। ग्रन्थस्य मङ्गलाचरणे अन्तिमपद्येन च ज्ञायते यत् अस्य वंशः लौगाक्षी भास्करश्च नाम इति। तत्त्वकौमुद्यामपि आत्मानं भास्करशर्मा इति स्वयं प्रतिपादयति। अस्य अपरः ग्रन्थः तत्त्वकौमुदी। तत्र स्वस्य नाम भास्करः इत्येवं रूपेण निर्दिशति। एवञ्च अस्यैव ग्रन्थस्य अन्ते नाम अर्थसंग्रहस्य अन्ते लौगाक्षी वंशोद्भवः स्वयं भास्करः इत्येवं रूपेण सूचयति। अतः लौगाक्षिवंशीयः भास्करशर्मा अयम् इत्येवं रूपेण ज्ञायते। अस्तु, परन्तु तत् पिता मुद्गलः, पितामहः रुद्रः इत्येतस्मिन् विषये तु कीत् प्रतिपादितग्रन्थः एव आधारः इत्येवं रूपेण ज्ञायते। इंडियन् लॉजिक् इत्यर्थः। केचन विद्वांसः मङ्गलाचरणस्थेन वासुदेवपदेन रमापदेन च स्वीयौ पितरौ नमस्कृतौ इति वदन्ति। वासुदेवम् एवञ्च रमाम् इत्येवं रूपेण सूचयति मङ्गलाचरणपद्ये।
अतः अस्य सूर्यनारायणः कुत्र अस्ति शास्त्रसिद्धान्तदेवता मीमांसा परिभाषे तत्र अस्ति एतत् मीमांसा परिभाषा तत्र वासुदेवं रमाकान्तम् इत्येवं रूपेण सः मङ्गलाचरणे दर्शयति तो वासुदेवः वासुदेवं नमस्करोति रमाकान्तम् इत्येवं रूपेण वदति अतः अयं रमायाः कान्तः अत्यन्तं समीपस्थः प्रियः कः भवेत् वासुदेवः इत्येत् सः वासुदेवः पिता रमा तस्य माता इत्येवं रूपेण केचन उपपादयन्ति परन्तु एवं नास्ति रमाकान्तं वासुदेवं भजेति चेत् परमपुरुषमेव सः निर्दिशति केचन विद्वांसः मङ्गलाचरणस्थेन वासुदेवपदेन रमापदेन च स्वीयौ पितरौ नमस्कृतौ इति वदन्ति केचन इत्युक्त्या एव अस्वारस्यं ज्ञायते किं वदन्ति केचन वदन्ति इत्यर्थः परन्तु स्वारस्यं नास्ति तत्र इत्यभिप्रायः नाम वस्तुस्थितिरूपेण उपपादयितुं न शक्यते इत्यभिप्रायः साक्षात् परमात्मानमेव वासुदेवं श्रीकृष्णं तत्र नौति लक्ष्मीनारायणं नौति परन्तु एते मातापित्रोः नाम इति वदन्ति परन्तु तत्र प्रमाणं तावद्रूपेण उपलब्धं न भवति न्यायग्रन्थे तत्त्वकौमुद्याख्येपि विष्णुरमापदे प्रयुक्ते स्तः तत्र कारणं किं पुनः विष्णुपदं रमापदं तत्र प्रयुक्तं वर्तते अतः विष्णुः रमा इति चेत् सः अत्र वासुदेवरूपेण उक्तः अत्र विष्णुरूपेण सः नारायणः एव उक्तः इत्येवं रूपेण ज्ञायते परं नेदं सङ्गच्छते विष्णुरमापदेन देवस्मरणं कृतमनेन न मातापित्रोः अतः कैश्चिद्भिः उच्यमानविषये प्रामाणिकता नास्ति इत्यभिप्रायः लौगाक्षिभास्करस्य जन्मस्थानविषये तु मतद्वयं वर्तते मीमांसा कुसुमाञ्जलिकारः डॉक्टर उमेशमिश्रः अन्ये च कुसुमाञ्जलिकारः नाम उदयनाचार्यः एवम् उमेशमिश्रः एवम् अन्ये च आचार्याः एतं दाक्षिणात्यं मन्वते लौगाक्षिभास्करः दाक्षिणात्यः इत्येवं रूपेण उपपादयन्ति किन्तु तत्त्वकौमुदीस्थ मणिकर्णिकापदेन तत्त्वकौमुद्यां मणिकर्णिकापदमायाति अतः मणिकर्णिकादेशः इति तदानीं मणिकर्णिका इति तु वाराणसी समीपे आयाति काशीमध्ये आयाति अतः काशीस्थः अयम् इत्येवं रूपेण मनुते अयं षोडशशताब्द्यां समभवत् इति सर्वेषाम् ऐतिह्यविदां निर्णयः षोडशशताब्द्यां क्रिस्तशक षोडशशताब्दी चेत् 1600 मध्ये एव आसीत् इत्यर्थः लौगाक्षिभास्करस्य मीमांसादर्शने अर्थसङ्ग्रहः कणाददर्शने तत्त्वकौमुदी इति इत्थं द्वावेव ग्रन्थावाप्यते ग्रन्थौ अवाप्यते ग्रन्थौ अवाप्यते अवाप्यन्ते प्राप्यन्ते इत्यर्थः द्वयोः एव ग्रन्थयोः प्राप्तिः एका तत्त्वकौमुदी एका अपरा अर्थसङ्ग्रहः एकः मीमांसाग्रन्थः अपरः न्यायग्रन्थः तदपि प्राचीनन्यायग्रन्थः तत्त्वकौमुदी इति ग्रन्थद्वयं तत्र उपलभ्यते एतेषाम् इत्यर्थः कृतिकारस्य अनन्तरं च कृष्णयज्वायोऽयम् इदानीम् अस्माभिः पाठ्यक्रमरूपेण पठ्यमानग्रन्थस्य कर्ता कः कृष्णयज्वा मीमांसा परिभाषानामकग्रन्थस्य कर्ता परिभाषा नाम तान्त्रिकसङ्केतः तन्त्रं नाम शास्त्रं शास्त्रीयसङ्केतः शास्त्रीयपारिभाषिकशब्दाः इत्यर्थः परिभाषा तान्त्रिकसङ्केतः तन्त्रसम्बन्धी टेक्निकल वर्ड्स मीमांसा संबंधी
टेक्निकल् वर्ड्स् ये वर्तन्ते तेषां पूर्णरूपेण अस्मात् परिचयः भवति। टेक्निकल् वर्ड्स् अवगतं चेत् उद्ग्रन्थेषु तदाधारेण प्रतिपाद्यमानाः विषयाः स्फुटरूपेण अवगताः भवन्ति। अतः मीमांसा परिभाषा इत्येवं रूपेण ग्रन्थस्य रचनां करोति। एतस्य कृष्णयजुनः मातापित्रोः नाम सूर्यनारायणः त्रिपुरसुन्दरी। सूर्यनारायणं वन्दे मातरं त्रिपुरसुन्दरीम् इति वदति। अतः स्फुटरूपेण मातापित्रोः तत्र निर्देशोऽस्ति। ग्रन्थस्य मङ्गलपद्ये एव कीर्तितं। मीमांसा परिभाषः नामकः ग्रन्थः सरलः अयं ग्रन्थः इति वदति। अध्ययनसमये एव ज्ञायते सारल्यं मीमांसायां ज्ञानमवाप्तुं विद्यार्थिभिः इदं पुस्तकम् अधीयते। मीमांसाशास्त्रस्य ज्ञानं प्राप्तुम् अयं ग्रन्थः तैः अधीयते। नाम तच्छास्त्रे प्रवेष्टुम् अस्य ग्रन्थस्य उपयोगं कुर्वन्ति। अत एव कृष्णयजुः मीमांसिकसम्प्रदाये एव प्रसिद्धः। नाम प्रकरणग्रन्थस्य आधारेणैव अयम् एतस्मिन् प्रसिद्धः इत्यर्थः। अभूत् अनेन अयं पाठः पूर्णः। ग्रन्थानां ग्रन्थकर्तॄणां च परिचयः इति। तदग्रे स्वाध्यायः तत्परिपूर्य श्रावयतु पूर्णरूपेण, लेखनार्थं प्रयत्नः भवतु। तदनन्तरम् अग्रिमः पाठः भविष्यति। अद्यैव भवति चेत् अद्यैव श्रावयतु, अनन्तरं चेत् अनन्तरं करोतु। जय श्रीमन्नारायण। श्रीमते रामानुजाय नमः।